विशिष्ट परब्रह्मानुभवं परमं फलं मुक्तिरूपं प्रतिजीवं संभवति इतिहाः इति प्रतिपत्तव्यम् इति उक्त्वा एषः दासः इदानीम् एतावत् उक्त्वा एव विरमति। अनन्तरवैशतस्रव्याप्यनारायण तैत्तिरीयश्रुतिः अनेन मयि इदानीम् अस्तु इति तैत्तिरीयश्रुतिः छान्दोग्यश्रुतिश्च त्यक्ता अनेन सुदर्शन काफ्ले नामधेयेन छात्रेण व्युत्पित्सुना इदानीं व्युत्पन्नः नास्ति, आचार्याणाम् अनुग्रहेण व्युत्पन्नः भवेत्। इतः परं दासः एव अत्यन्तम् अल्पीयसा कालेन ब्रह्मविचारारम्भसमर्थनं वादावलीदिशा निवेद्य विरमति। श्रीमच्छठार्यतिराजकृपावलम्बं सौम्योपयन्त्री गगनाद्रिमुनीन्द्रभक्तं वेदान्तयुग्मविशदीकरणप्रवीणं रामानुजं यतिवरं गुरुमाश्रयामः। अथातो ब्रह्मजिज्ञासा इति वेदान्तसूत्रेषु प्रथमं सूत्रम्। अनेन सूत्रेण ब्रह्मविचारः कर्तव्यः इति सिद्धान्त्यते। ब्रह्मविचारे कर्तव्यत्वं साध्यते। कं प्रति साध्यते? यः ब्रह्मविचारः कर्तव्यः इति मनुते तं प्रति न साधनीयं, सिद्धसाधनं भवति। सः पूर्वमेव ब्रह्मविचारस्य कर्तव्यत्वम् अङ्गीकरोति। तर्हि कं प्रति साधनीयं? यः ब्रह्मविचारः कर्तव्यः इति न मनुते, ब्रह्मविचारे कर्तव्यत्वं नास्ति इति मन्यते, तं प्रति इदं साधनीयं। किञ्च नास्तिकं प्रति अपि इदं न साधनीयं। कुतः? अथातो धर्मजिज्ञासा इत्यत्र धर्मपदेन निखिलस्यापि वेदार्थविचारस्य प्रतिज्ञातत्वम् अस्ति इति श्रुतप्रकाशिकायां टीकायाम् उक्तं। सर्वोपि वेदार्थः अत्र विचारणीयः इत्युक्तं। तर्हि यः तावत् अथातो धर्मजिज्ञासा इत्यत्र पूर्वकाण्डप्रतिपादित धर्मविचारस्य कर्तव्यत्वम् अनुमन्यते, वेदान्तप्रतिपाद्य ब्रह्मविचारस्य कर्तव्यत्वं न मनुते, तं प्रत्येव अथातो ब्रह्मजिज्ञासा इति सूत्रेण ब्रह्मविचारस्य कर्तव्यत्वं साध्यते। तर्हि सः पूर्वपक्षी कः? सः प्राभाकरः इति अत्यन्तं युक्तम् उच्यते विशिष्टाद्वैतिभिः। तं प्रत्येव ब्रह्मविचारस्य कर्तव्यत्वं साधयितुं युक्तम्, अन्यं प्रति एतत् साधयितुमेव न शक्यते इति। अस्तु, प्राभाकराणां पूर्वपक्षः कः तर्हि? तैः कीदृशः पूर्वपक्षः उच्यते? यस्य पूर्वपक्षस्य निरासार्थं सूत्रकारेण इदं सूत्रितम्। ब्रह्मविचारः कर्तव्यत्वाभावान् इति तैः वक्तुं न शक्यते प्राभाकरैः। कुतः? अत्र पक्षः ब्रह्मविचारः कर्तव्यत्वाभावः तत्र साध्यते, परन्तु प्राभाकरमते अयं पक्षः एव अप्रसिद्धः, तैः ब्रह्मणः एव अनङ्गीकारात्। पक्षाप्रसिद्धिः दोषः भवेत् यदि एतादृशः पक्षनिर्देशः क्रियते। न च निरतिशय उत्कर्षवत्वरूपं बृहत्त्वं ब्रह्मपद प्रवृत्तिनिमित्तं तादृशबृहत्त्वं प्राभाकरैः जीवे एव अङ्गीक्रियते। निरतिशय उत्कर्षवत्वरूपं बृहत्त्वं कर्मानुष्ठातरि जीवे एव तैः अङ्गीक्रियते। अतः ब्रह्मपदशक्यः जीवः भवति। ततश्च ब्रह्मपदार्थस्य प्रसिद्ध्या ब्रह्मविचारः इति पक्षोपि प्रसिद्ध्यति इति तु वक्तुं न शक्यते। यतः ब्रह्मपदं बृहति बृंहयति तस्मादुच्यते परं ब्रह्म इति
अथर्वशिरश्रुत्यनुरोधेन ब्रह्मपदार्थः कः तत्श्रुत्यनुरोधेन एवं वक्तव्यम् अचित् गत स्थूल अवस्थारूपं यत् बृहत्वं चिद्गत सर्वज्ञत्वरूपं यत् बृहत्वम् एतादृश चित् अचित् उभयगत बृहत्व हेतुभूत संकल्पवत्वे सति अनंत कल्याण गुणाकरत्वे सति परममहत् परिमाणवत्वं ब्रह्मपद प्रवृत्तिनिमित्तम् इति विशिष्टाद्वैतिभिः उच्यते। तत्र भाष्यकारैरेव स्वरूपेण गुणैश्च यत्र अनवधिकातिशयं बृहत्वं तस्यैव ब्रह्मत्वं कण्ठतः एव भाष्यकारैः उक्तम्। अतः एतादृशमेव प्रवृत्तिनिमित्तवत् ब्रह्मपदं वक्तव्यम्। प्राभाकरैः एतादृशं ब्रह्मत्वं तु नाङ्गीक्रियते। कुतः नाङ्गीक्रियते प्राभाकरैः? अचिद्गत स्थूलावस्थः रूप बृहत्व हेतुभूत संकल्पवत्वं जीवे संभवति वा न प्राभाकरणं मते संभवति। कर्मानुष्ठातरि जीवे अलौकिक शक्ति संपन्ने एतादृशी शक्तिः संभवति। परममहत् परिमाणवत्वरूपं बृहत्वमपि तस्मिन् तैः अङ्गीक्रियते। कल्याणगुणाकरत्वमपि कथञ्चित् तैः अङ्गीक्रियतां, परन्तु ज्ञान आनन्त्यरूपं यत् सर्वज्ञत्वरूपं बृहत्वं तस्य कारणं कर्म एव, न तु जीवस्य संकल्पः। संकल्पेन कोऽपि जीवः सर्वज्ञः न भवति इति कृत्वा सार्वज्ञं प्रति संकल्पः न हेतुः कर्मैव हेतुः। अतः चिद्गत बृहत्व हेतुभूत संकल्पवत्वं जीवे नायाति इति कृत्वा एतादृश ब्रह्मत्वं प्राभाकरैः अङ्गीकर्तुं न शक्यते। तर्हि तैः कथं पूर्वपक्षः क्रियते? ब्रह्मविचारः न कर्तव्यः इत्यत्र ब्रह्मपदार्थः कः उच्यते इति चेत् एवं वक्तुं शक्येत इति विचारयामः। अस्माभिः यादृशं ब्रह्मत्वं निरुक्तं तादृश ब्रह्मत्व विशिष्ट विचारत्वेन न पक्षनिर्देशः। तादृश विचारत्वं न पक्षतावच्छेदकं, किन्तु ब्रह्मपदार्थः प्रसिद्धः, तेषामपि प्रसिद्धः। ते वैदिकाः, वेदेष्वेव ब्रह्म शब्दः श्रूयते। अतः ब्रह्म वेदे श्रूयमाणस्य ब्रह्म शब्दस्य कश्चिदर्थः तैः वर्णनीयः। यः अर्थः वर्ण्यते तादृश अर्थविषयकविचारः एव अत्र पक्षः। ब्रह्मपदार्थविषयकविचारत्वं पक्षतावच्छेदकम् अङ्गीक्रियते तैः। एवमुच्यते चेत् को दोषः? तर्हि कः ब्रह्मपदार्थः? तन्मते जीवः एव ब्रह्मपदार्थः। तर्हि अनुमाने पक्षः कः भवति? श्रुतिषु श्रूयमाणं यत् ब्रह्मपदं तद्विचारः कर्तव्यत्वाभाववान् इति तैः साधनीयं, परन्तु तैः एवं साधयितुं न शक्यते। ब्रह्मविचारो नाम जीवविचारः एव पर्यवस्येत्। तेषां मते जीवविचारः कर्तव्यः इत्येव ते वदन्ति। यतः कर्मणि जीवस्य अधिकारिणः अङ्गत्वात् कर्म अंग विचारावसरे अधिकारिणः जीवस्यापि स्वरूपस्य विचारणीयत्वात् ब्रह्मविचारः तन्नाम जीवविचारः तेषां कर्तव्यः एव भवति। तत्र कर्तव्यत्वाभावसाधने अपसिद्धान्तः स्यात्। अतः ब्रह्मविचारः कर्तव्यत्वाभाववान् इति प्राभाकरैः कथमपि वक्तुं न शक्यते। तर्हि तैः कथं उच्यते? एवमुच्यते तैः एवमेव न तैः किं साध्यते? कर्तव्यत्वाभावः साध्यते। कर्तव्यत्वाभावः कुत्र साध्यते? ब्रह्मविचारे साध्यते। एवं खलु? तन्नाम पक्षः सिद्धः भवेत्। तत्र मणिमयपर्वते वह्निः केनापि न साध्यते। वह्निर्वा वह्न्यभावो वा वह्नौ एव पर्वते एव साध्यते। मणिमय काञ्चनमयपर्वते तु न साध्यते। कुतः न साध्यते?
काञ्चनमयपर्वतः अप्रसिद्धः, अतः अप्रसिद्धे पक्षे किमपि साध्यं साधयितुं न शक्यते। किल चार्वाकः ईश्वरो नास्ति इति साधे चेत् चार्वाकस्य मते ईश्वरः न सिद्धः। अस्तु, एवं वदामि तर्हि तैः एवं साधनीयं, ब्रह्म नास्ति इत्येव साधनीयं। भवदभिमत ब्रह्म नास्ति इति तत्र नास्तित्वमेव साधनीयं, तत्र कर्तव्यत्वाभावः न साधनीयः। तर्हि एवं अतः तैः कथं पूर्वपक्षः उच्यते? एवम् उच्यते तैः, ब्रह्मविचारः नाम जीवविचारः एव इदानीं तेषां मते। ब्रह्मविचारः कर्मविचारसमाप्तिकालीन कर्मविचारसमाप्तिकालाधिकरणवृत्ति ध्वंस एवं न। ब्रह्मविचारः कर्मविचारसमाप्ति कालोत्तर कर्तव्यत्वाभाववान्। किं ब्रह्मविचारः कर्मविचारसमाप्त्यनन्तर कर्तव्यत्वाभाववान्। तन्नाम कर्मविचारानन्तरं ब्रह्मविचारो न कर्तव्यः इति तैः साध्यते। कथम् एवं तत्र हेतुः कः इति चेत् कार्य अन्वितार्थविषयकत्वात् इति हेतुः। कः हेतुः? कार्यान्वितार्थविषयकत्वात् इति। यतः ब्रह्मविचारः सर्वोपि विचारः तेषां मते, सर्वोपि वाक्यार्थविचारः तेषां मते कार्यान्वितार्थविषयकः एव। सिद्धवस्तुनि विचारः एव न सम्भवति, सिद्धवस्तु वाक्यार्थः एव न सम्भवति इति तेषां मतम्। अतः सिद्धे व्युत्पत्तेः अभावात् सिद्धं वस्तु वाक्यार्थः एव न भवति। अतः योऽपि विचारः ससर्वोऽपि कार्यान्वितार्थविषयकः एव भवति। यतः ब्रह्मविचारोऽपि कार्यान्वितार्थविषयकः, अतः ब्रह्मविचारः किं कर्मविचारसमाप्ति अनन्तर कर्तव्यत्वाभाववान्। कथं? यागादिविचारवत्। यः न कर्म एव ब्रह्म न, जीवैव जीवस्य एव कर्मकर्तुः जीवस्य प्रशंसार्थमेव श्रुतिः जीवं ब्रह्मपदेन वदति इति तैः उच्यते। कर्मविचारसमाप्त्यनन्तरं समाप्त्यनन्तरं ब्रह्मविचारः न कर्तव्यः इति। कर्मविचारप्रसङ्गे एव ब्रह्मविचारः कर्तव्यः इति तथा न आगच्छति वा? एवमेवं तैः तथैव उच्यते। कर्मविचारप्रसङ्गे एव ब्रह्मविचारस्य कृतत्वात् कर्मविचारानन्तरकालीनविचारविषयत्वं ब्रह्मविचारे नास्ति इत्येव तदेव उच्यते। एवमेवं सत्यं, भवदुक्तं समीचीनमेव। तैः एवम् तेषाम् अयमेव आशयः। कर्मविचारकाले एव ब्रह्मविचारस्य सम्पन्नत्वात् तथा सति कर्मब्रह्मणोः तत्र भिन्न भेदः उच्यते वा? कर्म एव ब्रह्म इति? न तथा न एव। कर्मविचारप्रसङ्गे यः ब्रह्मविचारः क्रियते तथा न एवं यागस्य विचारवेलायामेव यागाङ्गभूतयोः मन्त्रदेवतयोः अपि विचारः भवति। विचारः नाम स्वरूपस्यैव विचारो न भवति, अङ्गानामपि विचारः भवति। तत्र इति कर्तव्यतायाः अपि विचारः भवति। तथैव कर्मणः विचारप्रसङ्गे एव कर्माङ्गभूतस्य अधिकारिणः अपि विचारो भवति। अदान कर्मब्रह्मणोः कर्मजीवयोः ऐक्यं तु नोच्यते। इदानीं ब्रह्मविचारे कार्यान्वितार्थविषयकत्वं साधनीयं। किं साधनीयं? ब्रह्मविचारे कार्यान्वितार्थविषयकत्वं साधनीयम्, अन्यथा विशिष्टाद्वैतिना तत्र स्वरूपासिद्धिः दोषः उच्यत। भवदुक्तः यः हेतुः कार्यान्वितार्थविषयकत्वम् इति हेतुः, सः हेतुः ब्रह्मविचारे नास्ति। अतः अयं हेतुः स्वरूपासिद्धः इति उच्यते। तदर्थं तैः अपरमनुमानमुच्यते। तत्र हेतोः पक्षे साधनाय ब्रह्मविचारः कार्यान्वितार्थविषयकः। कथं? कार्य अनन्वितार्थ अविषयकत्वे सति सविषयकत्वात् इति। कार्य अनन्वितार्थ अविषयकत्वे सति। कार्य अनन्वितः अर्थः नाम सिद्धार्थः, सिद्धं वस्तु।
तद् अविषयकत्वे सति सविषयकत्वात् इति द्वितीयमनुमानमुच्यते। अनेन यः यद्विषयक यः यद् अनन्वितार्थ अविषयकत्वे सति सविषयकं तत् विषयकमिति सामान्यमुखी व्याप्तिः अत्र सम्भवति। विचारः सविषयकः एव भवति। तत् उभयवादिसम्मतं तत् ब्रह्मविचारो नाम सविषयकः एव भवति। तत्र साधनीयं नास्ति, सर्वसम्मतं तत्। कार्य अनन्वितार्थ अविषयकत्वम् इदानीं साधनीयं तैः, सत्यन्तं साधनीयम्। अन्यथा अस्माभिः किं भागासिद्धिः दोषः दीयेत। अतः भागासिद्धिपरिहाराय पुनः तैः तृतीयमनुमानमुच्यते। ब्रह्मविचारः कार्य अनन्वितार्थ अविषयकः हेतु वाक्यार्थविचारत्वात् पूर्वकाण्डविचारवत् इति। कथम् अत्र हेतुसाध्ययोः कथं सम्बन्धः? यः वाक्यार्थविचारः सः सर्वोपि कार्य अनन्वितार्थ अविषयकः सिद्ध अविषयकः। यतः वाक्यार्थश्चेत् सः कार्यान्वितः एव भवति। सिद्धे व्युत्पत्त्यभावात् सिद्धस्य वस्तुनः वाक्यार्थत्वमेव न सम्भवति। अतः वाक्यार्थस्य विचारः भवति चेत् सविचारः कार्यान्वितस्यैव अर्थस्य भवति। कार्य अनन्वितस्य अर्थस्य सः विचारो न भवति इति कृत्वा कार्य अनन्वितार्थ अविषयकः सः विचारः भवति इति हेतुसाध्ययोः व्याप्तिः तैः प्रदर्श्यते। अत्रैव सूत्रकाराः तृतीये एव येषाम् अनुमाने दोषं प्रदर्शयितुं सिद्धेऽपि व्युत्पत्तेः सम्भवात् सिद्धस्यापि अर्थस्य वाक्यार्थत्वस्य सम्भवात् वाक्यार्थविचारः कार्य अनन्वित सिद्धविषयकोऽपि भवति इति तेषां मते दोषं प्रदर्शयन् ब्रह्मविचारः कर्मविचारसमाप्त्यनन्तरकर्तव्यत्ववान् कर्मविचारहेतुकत्वात् इति अनुमानम् अभिप्रयन् अथातो ब्रह्मजिज्ञासा इति सूत्रं भगवान् बादरायणः निर्माति इति निरूपितं। एतावता दासः विरमति। श्रीमतेर्मिजामातृमुनीन्द्राय महात्मने श्रीरङ्गवासिने भूयात् नित्यश्री नित्यमङ्गलं। स्वमिजामातृयोगीन्द्रपादरेखास्वरूपिणे वानाद्रियोगिने नित्यं शेषां शायास्तमङ्गलम्। महत्या आरभट्या इयं यतिराजमतसंवर्धिनी सभा श्रीस्वामिनां सन्निधानेन श्रीस्वामिनां परिकराणां श्रीस्वामिनामपि सन्निधानेन सुसम्पन्नम् इति अस्माकं हृदये विद्यमानां कृतज्ञताम् आविष्कर्तुं वयं शब्दानमेव न विन्देमहि। प्रसृमनं च हर्षवेगं मातुम् अस्माकं तत्र सामर्थ्यमेव नास्ति। इतोपि भूयः आचार्याणाम् अनुग्रहमेव कामयमानाः सर्वे वयम् आचार्याणां चरणयोः कोटिशः धन्य इति धन्यवादान् व्याहरामः। श्रीकान्तस्वामी आचार्याणाम् अन्येषां सर्वेषामपि अत्र स्वामिनाम् आगमनात् पूर्वं रायसं स्वामिनः विराजमानाः एतां सभां तैः आरब्धं तेषामपि कृते धन्यवादान् व्याहृत्य सर्वस्यापि अस्य आयोजनस्य मूलभूतान् अस्य देवस्थानस्य तत्र
अस्मिन् देवस्थाने स्वामिनामेव प्रातिनिध्यं कुर्वाणान् आचार्यान् यतीन्द्राचार्यवर्यान् अपि प्रणम्य अस्य सर्वस्यापि आयोजनस्य ये समितिसदस्याः सन्ति तान् सर्वान् अपि प्रणम्य आचार्यान् अपि प्रणम्य वक्तॄन् सर्वान् विशेषतः प्रणम्य पुनः बुभूषून् छात्रान् पुनः स्वामिनां अनुग्रहः भूयादिति आशास्य विरमति दासः। श्रीमते रामानुजाय नमः। अरे अब स्वामी का मंगलाशासन वरमंका घटयति पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते तिथिराजफणिराजवतारमणे प्रबलपाषण्डतमोहरणभानोर्जयति वरवरमुनीन्द्रपदपद्मवधुप्रत्रयन्तयुग्मसारविशदीकारप्रभो प्रणतार्तिहरणप्रवणश्रीवानाचलेतिपतेर्विजयी भव विजयी भव विजयी भव। स्वामीले के भन्दै भन्नुहुन्छ अनुग्रह हुँदैछ के भन्नु भन्नु दाजुले भन्दै हुनुहुन्छ आर्यावृत पुण्यभूमि समाचरणको अधिकारहरू दिन्छु। म दाससँग अब यहाँ धेरै हजुरहरूले अनुग्रह गर्दा दासलाई सङ्कट हुन्छ। वैदेशिकानां न दीयते।